श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिरेभ्यो। नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। षोडशः सर्गः। षोडशः सर्गः। हनुमत्परीतापः। हनुमत्परीतापः। प्रशस्यतु प्रशस्तव्याम्। प्रशस्यतु प्रशस्तव्याम्। सीतां तां हरिपुङ्गवः। सीतां तां हरिपुङ्गवः। प्रशस्यतु प्रशस्तव्याम्। प्रशस्यतु प्रशस्तव्याम्। सीतां तां हरिपुङ्गवः। सीतां तां हरिपुङ्गवः। गुणाभिरामं रामं च। गुणाभिरामं रामं च। पुनश्चिन्तापरोऽभवत्। पुनश्चिन्तापरोऽभवत्। गुणाभिरामं रामं च। गुणाभिरामं रामं च। पुनश्चिन्तापरोऽभवत्। पुनश्चिन्तापरोऽभवत्। प्रशस्यतु प्रशस्तव्याम्। सीतां तां हरिपुङ्गवः। गुणाभिरामं रामं च। पुनश्चिन्तापरोऽभवत्। समुहूर्तमिव ध्यात्वा। समुहूर्तमिव ध्यात्वा। बाष्पपर्याकुलेक्षणः। बाष्पपर्याकुलेक्षणः। समुहूर्तमिव ध्यात्वा। समुहूर्तमिव ध्यात्वा। बाष्पपर्याकुलेक्षणः। बाष्पपर्याकुलेक्षणः। सीतामाश्रित्य तेजस्वी। सीतामाश्रित्य तेजस्वी। हनुमान् विललापः। हनुमान् विललापः। सीतामाश्रित्य तेजस्वी। सीतामाश्रित्य तेजस्वी। हनुमान् विललापः। हनुमान् विललापः। समुहूर्तमिव ध्यात्वा। बाष्पपर्याकुलेक्षणः। सीतामाश्रित्य तेजस्वी। हनुमान् विललापः। मान्या गुरुविनीतस्य। मान्या गुरुविनीतस्य। लक्ष्मणस्य गुरुप्रिया। लक्ष्मणस्य गुरुप्रिया। मान्या गुरुविनीतस्य। मान्या गुरुविनीतस्य। लक्ष्मणस्य गुरुप्रिया। लक्ष्मणस्य गुरुप्रिया। यदि सीतापि दुःखार्ता। यदि सीतापि दुःखार्ता। कालो हि दुरतिक्रमः। कालो हि दुरतिक्रमः। यदि सीतापि दुःखार्ता। यदि सीतापि दुःखार्ता। कालो हि दुरतिक्रमः। कालो हि दुरतिक्रमः। मान्या गुरुविनीतस्य। लक्ष्मणस्य गुरुप्रिया। यदि सीतापि दुःखार्ता। कालो हि दुरतिक्रमः। रामस्य व्यवसायज्ञा। रामस्य व्यवसायज्ञा। लक्ष्मणस्य च धीमतः। लक्ष्मणस्य च धीमतः। रामस्य व्यवसायज्ञा। रामस्य व्यवसायज्ञा। लक्ष्मणस्य च धीमतः। लक्ष्मणस्य च धीमतः। नात्यर्थं क्षुभ्यते देवी। नात्यर्थं क्षुभ्यते देवी। गङ्गेव जलदागमे। गङ्गेव जलदागमे। नात्यर्थं क्षुभ्यते देवी। नात्यर्थं क्षुभ्यते देवी। गङ्गेव जलदागमे। गङ्गेव जलदागमे। रामस्य व्यवसायज्ञा। लक्ष्मणस्य च धीमतः। नात्यर्थं क्षुभ्यते देवी। गङ्गेव जलदागमे। तुल्यशीलवयोवृत्तां। तुल्यशीलवयोवृत्तां। तुल्याभिजनलक्षणां। तुल्याभिजनलक्षणां। तुल्यशीलवयोवृत्तां। तुल्यशीलवयोवृत्तां। तुल्याभिजनलक्षणां। तुल्याभिजनलक्षणां। राघवोर्हति वैदेही। राघवोर्हति वैदेही। तं चेयम् असितेक्षणा। तं चेयम् असितेक्षणा। राघवोर्हति वैदेही। राघवोर्हति वैदेही। तं चेयम् असितेक्षणा। तं चेयम् असितेक्षणा। तुल्यशीलवयोवृत्तां। तुल्याभिजनलक्षणां।
राघवोऽर्हति वैदेही तं चेयम् असि तीक्ष्णा तां दृष्ट्वा नवहेमाभां तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियम् लोककान्तामिव श्रियम् तां दृष्ट्वा नवहेमाभां तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियम् लोककान्तामिव श्रियम् जगाम मनसा रामम् जगाम मनसा रामम् वचनं चेदमब्रवीत् वचनं चेदमब्रवीत् जगाम मनसा रामम् जगाम मनसा रामम् वचनं चेदमब्रवीत् वचनं चेदमब्रवीत् तां दृष्ट्वा नवहेमाभां लोककान्तामिव श्रियम् जगाम मनसा रामम् वचनं चेदमब्रवीत् अस्या हेतोर्विशालाक्ष्या अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः हतो वाली महाबलः अस्या हेतोर्विशालाक्ष्या अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः हतो वाली महाबलः रावणप्रतिमो वीर्ये रावणप्रतिमो वीर्ये कदम्भश्च निपातितः कबन्धश्च निपातितः रावणप्रतिमो वीर्ये रावणप्रतिमो वीर्ये कबन्धश्च निपातितः कबन्धश्च निपातितः अस्या हेतोर्विशालाक्ष्या हतो वाली महाबलः रावणप्रतिमो वीर्ये कबन्धश्च निपातितः विराधश्च हतः सङ्ख्ये विराधश्च हतः राक्षसो भीमविक्रमः राक्षसो भीमविक्रमः विराधश्च हतः सङ्ख्ये विराधश्च हतः राक्षसो भीमविक्रमः राक्षसो भीमविक्रमः वने रामेण विक्रम्य वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः महेन्द्रेणेव शम्बरः वने रामेण विक्रम्य वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः महेन्द्रेणेव शम्बरः विराधश्च हतः राक्षसो भीमविक्रमः वने रामेण विक्रम्य महेन्द्रेणेव शम्बरः चतुर्दशसहस्राणि चतुर्दशसहस्राणि रक्षसां भीमकर्मणा रक्षसां भीमकर्मणां चतुर्दशसहस्राणि चतुर्दशसहस्राणि रक्षसां भीमकर्मणा रक्षसां भीमकर्मणां निहतानि जनस्थाने निहतानि जनस्थाने शरैरग्निशिखोपमैः शरैरग्निशिखोपमैः निहतानि जनस्थाने निहतानि जनस्थाने शरैरग्निशिखोपमैः शरैरग्निशिखोपमैः चतुर्दशसहस्राणि रक्षसां भीमकर्मणां निहतानि जनस्थाने शरैरग्निशिखोपमैः खरश्च निहतः सङ्ख्ये खरश्च निहतः सङ्ख्ये त्रिशिराश्च निपातितः त्रिशिराश्च निपातितः खरश्च निहतः सङ्ख्ये खरश्च निहतः सङ्ख्ये त्रिशिराश्च निपातितः त्रिशिराश्च निपातितः दूषणश्च महातेज दूषणश्च महातेज रामेण विदितात्मना रामेण विदितात्मना दूषणश्च महातेज दूषणश्च महातेज रामेण विदितात्मना रामेण विदितात्मना करश्च निहतः सङ्ख्ये त्रिशिराश्च निपातितः दूषणश्च महातेज रामेण विदितात्मना ऐश्वर्यं वानराणां च ऐश्वर्यं वानराणां च दुर्लभं वालिपालितं दुर्लभं वालिपालितम् ऐश्वर्यं वानराणां च ऐश्वर्यं वानराणां च दुर्लभं वालिपालितं दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीवः अस्या निमित्ते सुग्रीवः प्राप्तवान्
प्राप्तवान् लोकसत्कृतम् प्राप्तवान् लोकसत्कृतम् अस्या निमित्ते सुग्रीवः अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतम् प्राप्तवान् लोकसत्कृतम् ऐश्वर्यं वानराणां च दुर्लभं बालिपालितम् अस्या निमित्ते सुग्रीवः प्राप्तवान् लोकसत्कृतम् सागरश्च मया क्रान्तः सागरश्च मया क्रान्तः श्रीमान् नदनदीपतिः श्रीमान् नदनदीपतिः सागरश्च मया क्रान्तः सागरश्च मया क्रान्तः श्रीमान् नदनदीपतिः श्रीमान् नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता पुरी चेयं निरीक्षिता अस्या हेतोर्विशालाक्ष्याः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता पुरी चेयं निरीक्षिता सागरश्च मया क्रान्तः श्रीमान् नदनदीपतिः अस्या हेतोर्विशालाक्ष्याः पुरी चेयं निरीक्षिता यदि रामः समुद्रान्तां यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् मेदिनीं परिवर्तयेत् यदि रामः समुद्रान्तां यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् मेदिनीं परिवर्तयेत् अस्या कृते जगच्चापि अस्या कृते जगच्चापि युक्तमित्येव मे मतिः युक्तमित्येव मे मतिः अस्या कृते जगच्चापि अस्या कृते जगच्चापि युक्तमित्येव मे मतिः युक्तमित्येव मे मतिः यदि रामः समुद्रान्तां मेदिनीं परिवर्तयेत् अस्या कृते जगच्चापि युक्तमित्येव मे मतिः राज्यं वा त्रिषु लोकेषु राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा सीता वा जनकात्मजा राज्यं वा त्रिषु लोकेषु राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् सीताया नाप्नुयात् कलाम् त्रैलोक्यराज्यं सकलं त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् सीताया नाप्नुयात् कलाम् राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यराज्यं सकलं सीताया नाप्नुयात् कलाम् इयं सा धर्मशीलस्य इयं सा धर्मशीलस्य मैथिलस्य महात्मनः मैथिलस्य महात्मनः इयं सा धर्मशीलस्य इयं सा धर्मशीलस्य मैथिलस्य महात्मनः मैथिलस्य महात्मनः सुता जनकराजस्य सुता जनकराजस्य सीता भर्तृदृढव्रता सीता भर्तृदृढव्रता सुता जनकराजस्य सुता जनकराजस्य सीता भर्तृदृढव्रता सीता भर्तृदृढव्रता इयं सा धर्मशीलस्य मैथिलस्य महात्मनः सुता जनकराजस्य सीता भर्तृदृढव्रता उत्थिता मेदिनीं भित्त्वा उदिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते क्षेत्रे हलमुखक्षते उत्थिता मेदिनीं भित्त्वा उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते क्षेत्रे हलमुखक्षते पद्मरेणुनिभैर्कीर्णा पद्मरेणुनिभैर्कीर्णा शुभैकेदारपांसुभिः शुभैकेदारपांसुभिः पद्मरेणुनिभैर्कीर्णा पद्मरेणुनिभैर्कीर्णा शुभैकेदारपांसुभिः शुभैकेदारपांसुभिः उत्थिता मेदिनीं भित्त्वा क्षेत्रे हलमुखक्षते पद्मरेणुनिभैर्कीर्णा
शुभैकेदारपांसुभिः विक्रान्तस्यार्यशीलस्य विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः संयुगेष्वनिवर्तिनः विक्रान्तस्यार्यशीलस्य विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः संयुगेष्वनिवर्तिनः स्नुषा दशरथस्यैषा स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी ज्येष्ठा राज्ञो यशस्विनी स्नुषा दशरथस्यैषा स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी ज्येष्ठा राज्ञो यशस्विनी विक्रान्तस्यार्यशीलस्य संयुगेष्वनिवर्तिनः स्नुषा दशरथस्यैषा ज्येष्ठा राज्ञो यशस्विनी धर्मज्ञस्य कृतज्ञस्य धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः रामस्य विदितात्मनः धर्मज्ञस्य कृतज्ञस्य धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः रामस्य विदितात्मनः इयं सा दयिता भार्या इयं सा दयिता भार्या राक्षसी वशमागता राक्षसी वशमागता इयं सा दयिता भार्या इयं सा दयिता भार्या राक्षसी वशमागता राक्षसी वशमागता धर्मज्ञस्य कृतज्ञस्य रामस्य विदितात्मनः इयं सा दयिता भार्या राक्षसी वशमागता सर्वान् भोगान् परित्यज्य सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता भर्तृस्नेहबलात्कृता सर्वान् भोगान् परित्यज्य सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता भर्तृस्नेहबलात्कृता अचिन्तयित्वा दुःखानि अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनम् प्रविष्टा निर्जनं वनम् अचिन्तयित्वा दुःखानि अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनम् प्रविष्टा निर्जनं वनम् सर्वान् भोगान् परित्यज्य भर्तृस्नेहबलात्कृता अचिन्तयित्वा दुःखानि प्रविष्टा निर्जनं वनम् सन्तुष्टा फलमूलेन सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता भर्तृशुश्रूषणे रता सन्तुष्टा फलमूलेन सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता भर्तृशुश्रूषणे रता या परां भजते प्रीतिम् या परां भजते प्रीतिम् वनेऽपि भवने यथा वनेऽपि भवने यथा या परां भजते प्रीतिम् या परां भजते प्रीतिम् वनेऽपि भवने यथा वनेऽपि भवने यथा सन्तुष्टा फलमूलेन भर्तृशुश्रूषणे रता या परां भजते प्रीतिम् वनेऽपि भवने यथा